कुलपतिनः डाक्टर् उमामहेश्वर महोदयाः एते विविधेषु स्थानेषु गत्वा अष्टावधानं कृतवन्तः। संस्कृतभाषया अष्टावधाने इमे सिद्धहस्ताः वर्तन्ते। एवमेव ततः पूर्वम् अस्माकं परिसरेपि अध्यापनकार्यं एतैः कृतं। संस्कृतभारत्याः अपि कार्याणि क्रियन्ते। संस्कृतसम्भाषण शिबिराणि उमामहेश्वर महोदयेन चालितानि। अनेके शिबिरार्थम् आगताः छात्राः संस्कृताध्ययनार्थं प्रविष्टाः। एवं उमामहेश्वर महोदयानां व्याख्यानं सम्प्रति भविष्यति। उमामहेश्वर महोदयस्य अध्ययनस्य विशिष्टं क्षेत्रं भवति वाचोयुक्तीनां क्षेत्रे अध्ययनम् उमामहेश्वर महोदयस्य वर्तते। सम्प्रति उमामहेश्वर महोदयान् प्रार्थये अस्मिन् सत्रे व्याख्यानं कृत्वा सर्वान् अत्र उपस्थितान् प्रेरयन्तु अस्माकं परिसरीयान् छात्रान् इति। स्वागतं भवतां कृते। नमो वाकं स्वागतं व्याहरामः। दिक्कालाद्यनवच्छिन्नानन्त चिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। श्रीगुरुभ्यो नमः। अत्र अत्यन्तं सन्तोषेण अहम् आगतः, ससन्तोषमत्र उपस्थितः अस्मि। प्रथमम् अत्र इयं कार्यशाला अत्यन्तं विशिष्टा। अत्र प्रतिवर्षं कदाचित् 30 अधिकाः कार्यशालाः भवेयुः, परन्तु इयं कार्यशाला कुतः विशिष्टा इत्युक्ते सर्वाः अपि कार्यशालाः अधिग्रहणात्मिकाः भवन्ति। नालेड्ज् गेन् इति उच्यते खलु, स्वीकरणरूपाः कार्यशालाः। परन्तु इयं कार्यशाला अभिव्यक्तिप्रधाना कार्यशाला। क्रियेटिव् एक्स्प्रेशन् इति वदामः खलु, सर्जनात्मक अभिव्यक्तिः इति, तत्पोषणाय इयं कार्यशाला प्रवृत्ता। अतः बह्व्यः अन्याः कार्यशालाः सञ्जायेरन्, परन्तु इयं कार्यशाला कुतः विशिष्टा इत्युक्ते भवतां सर्जनात्मकशक्तिं पुष्णाति इति हेतोः इयं कार्यशाला विशिष्टा। इतोपि अत्यन्तं धन्यतया अहं शृङ्गगिरिपरिसरं स्मरामि, तत्रापि विशेषतः शिक्षाशास्त्रविभागं स्मरामि। तत्र हेतुरपि कश्चन अस्ति। अस्माकम् अध्ययनकाले आवर्ष अथवा बहूनि वर्षाणि, 5 वर्षाणि प्रतिवर्षमपि नानाविधवर्गान् कर्तुम् अवकाशः आचार्यैः कल्प्यते स्म। बहुविधाः व्याकरणवर्गाः, प्रयोगकौशलवर्गः, व्याकरणवर्गः, भाषाबोधनवर्गः एवम् अथवा सङ्ख्यावर्गः, प्रयोगविस्तरवर्गः, बहुविधाः वर्गाः प्रवर्तन्ते स्म। तत्र बहुधा प्रयत्नाः अस्माभिः क्रियन्ते स्म। कथम् इतोपि सुन्दरतया बोधयितुं शक्यते, नूतनतया बोधयितुम् उपायाः के सन्ति, सर्वं चिन्त्यते स्म। तत्र बहुधा कौशलानि आसादितानि। मम क्षेत्रम् अन्यदिति हेतोः कदाचित् शिक्षाशास्त्रविभागे अहं न प्रविष्टः, परन्तु शिक्षाशास्त्रविभागस्य बहुधा अहं प्रीतिम् अनुभवामि, अनुभूतवान्। अतः तत्र धन्यताम् अहम् अर्पयामि, अत्यन्तं प्रीत्या अहं धन्यताम् अर्पयामि। साम्प्रतं वाचोयुक्तिविलासः इति अत्र कश्चन अंशः स्फुटीकर्तुम् इष्यते। आहत्य ह्यः कार्यशालायां कथायाः कल्पनाविकासः, कथासर्जनं कथम् इति किञ्चित् अस्माभिः नाम ज्येष्ठैः उपस्थापितमस्ति। एवमेव कथा कथं कथनीया, कथावाचकानां गुणाः के भवन्ति, एतादृशाः अंशाः चिन्तिताः। कथायाः महती शक्तिरस्ति। कथायाः शक्तिः का इति निरूपयितुमेव कश्चन कालः अपेक्षितः अस्ति। भवतु, कथायाः महती शक्तिरस्ति, परन्तु इदानीं परिस्थितिः का अस्ति, रील्स् भवति खलु, रील्स् मध्येपि एकं कैप्शन् ते यच्छन्ति। कैप्शन् किम् इत्युक्ते प्लीस् वेट् टिल् द एण्ड् इति। रील्स् मितिः का 60 सेकेण्ड्स्। 60 सेकेण्ड् अटेन्शन् स्पान् इति उच्यते खलु, तदस्ति वा जनानां? यतः तावदपि न पश्यन्ति। स्क्राल् कर्तुं सर्वेपि वयम् उद्युक्ता, मामपि योजयित्वा वदामि, सर्वेपि उद्युक्ताः भवेम। नाम जनानाम् एकाग्रता
व्याप्तिः अथवा एकाग्रतामितिः या वर्तते तद्विषयेपि अस्माभिः चिन्तनीयं। किमर्थं तादृशाः अंशाः अत्र उपस्थापिताः इत्युक्ते रोचकता अस्ति चेदेव जनाः इच्छन्ति, रोचकता वर्तते चेदेव जनाः अस्माकं वाणीं शृण्वन्ति। अतः वाणी अवश्यम् उपासनीया। वाणी कथायाः वाक् या प्रवर्तते सा कदाचित् विशिष्टगुणसंयुता वाक् भवेत्, तदा एव कथायाः भाषा सम्यक् भवति। प्रयोक्तव्याः शब्दाः, वाक्यशैली, परिच्छेदसंविधानं, कथासंविधानम्, अनन्तरं किञ्च कथायाः आन्तरङ्गिकशरीरं, ध्वनिः, पात्रविन्यासः, सौन्दर्यं, कथायाः नीतिः, एतादृशाः अंशाः अपि केचन सन्ति। किन्तु वस्तुतः शरीरदृष्ट्या वक्तव्यं चेत् कथाशरीरं तत्र शीर्षकतः उपसंहारपर्यन्तं बहवः अंशाः मुख्याः। तत्र वाक्यदृष्ट्या वाचोयुक्तिः इत्यंशः उपस्थाप्यते। वाचोयुक्तिः नाम का? वाचोयुक्तिः इति शब्दः भवद्भिः श्रुतो वा? न श्रुतः, परन्तु भवन्तः सर्वेपि जानन्ति मातृभाषायां प्रत्यहं वाचोयुक्तिप्रयोगाः भवद्भिः क्रियन्ते, परन्तु वाचोयुक्तित्वेन न जानन्ति तावदेव। लोकोक्तिः इत्यतः किञ्चिदिव भिद्यते वाचोयुक्तिः। इदानीं कस्यचित् औषधस्य सामर्थ्यं वर्णयितुं प्रयोगः क्रियते। इदम् औषधं रामबाणः इति वदन्ति वा न वा? हिन्दीभाषाया वाक्यमुच्यताम्। इदम् औषधं रामबाणः, हिन्दीभाषाया इलाज् किमपि वदन्ति, रामबाण इलाज् इति वदन्ति खलु। इदानीम् एवमेव कुलपतीनाम् आदेशः कश्चन भवति अथवा अधिकारिणाम् आदेशः भवति, अत्यन्तं पालनीयः कठोरः आदेशः भवति, तदा एकं विशेषणं प्रयुज्यते किम्, अथवा किञ्चित् एकं पदं प्रयुज्यते। पत्तर्की एकः शब्दः प्रयुज्यते, जानन्ति वा? अत्यन्तं पालनीया एव आज्ञा, कथञ्चिदपि सा उल्लङ्घितुं न शक्यते। सुग्रीवं स्मरन्ति वा? सुग्रीवाज्ञा इति प्रयोगः क्रियते। सुग्रीवाज्ञा अन्यत्र नास्ति। अस्तु, इतोपि मर्यादा न उल्लङ्घनीया इत्यर्थे कश्चन प्रयोगः क्रियते। काचित् लक्ष्मणरेखा एतादृशाः प्रयोगाः बहवः सन्ति। इमे प्रयोगाः अस्माकं भाषायाः सौष्ठवं वर्धयन्ति। अपेक्षिताः इमे प्रयोगाः, तत् पश्यामः। तत्र तावत् भाषाभूषणानि सहजतया अत्र निरूपणं क्रियते। अत्र सुभाषितानि, न्यायाः, अलङ्काराः, लोकोक्तयः, आभाणकानि, प्रहेलिकाः, वाग्रूढयः, एवमेव सूक्तिः, एवम् एतादृशप्रकाराः बहवः सन्ति। नाराशंसि, आतोद्यं, ब्रह्मोद्यम् इति शब्दः अस्ति। एवमेव लौकिकन्यायाः, शास्त्रीयन्यायाः, बहवः अंशाः सन्ति। तस्य विषये साम्प्रतं विस्तारः न उद्दिष्टः। अत्र वाचोयुक्तिः इत्येव किञ्चित् पश्यामः। कूपमण्डूकः इति शब्दः प्रसिद्धः, ज्ञायते वा? तस्य तात्पर्यं किम्? इति सत्यं, तस्य अभिप्रायः कः, कस्मिन् अर्थे प्रयुज्यते? कूपमण्डूकः इति एषः अर्थः खलु। कूपः अस्ति, मण्डूकः अस्ति, कूपमण्डूकः इत्यर्थे प्रयुज्यते वा? कस्मिन् अर्थे प्रयुज्यते? सीमितपरिसीमायुक्तः, सीमित अथवा परिमितज्ञानवान् अथवा अल्पज्ञानवान् अथवा लोकज्ञानशून्यः इति सामान्यतः अर्थः प्राप्यते। ईदृशाः शब्दाः साम्प्रतम् उद्दिष्टाः। सहजतया चिन्त्यतां, कूपमण्डूकः इति कश्चन शब्दः अस्ति। इदानीम् अयं शब्दः न प्रयुक्तः चेत् भवद्भिः कथायां परिच्छेदविन्यासः कीदृशः कृतः भवति? अयं किमपि न जानाति, अस्य लोकज्ञानं नास्ति, अयञ्च किं बाह्यप्रपञ्चेन सह व्यवहारं न करोति, अथवा अस्य व्यवहारकौशलं नास्ति, एषः केवलं किञ्चिदेव जानाति, स्वस्थाने एव रमते। एवं बहुधा वाक्यैः भवद्भिः प्रयोगः करणीयः भवति। परन्तु तत्सर्वमपि परिहृत्य एकेन शब्देन तत्सर्वमपि वक्तुं शक्यते। अयं शब्दः तथा समर्थः अस्ति। ईदृशाः शब्दाः वाचोयुक्तिशब्देन व्यपदिष्टाः। किञ्च
अत्र विशेषः कः इत्युक्ते इमे शब्दाः बहुधा लाक्षणिकाः शब्दाः लाक्षणिकाः लक्षणव्यापारेण इमे शब्दाः अस्माभिः बुध्यन्ते नाम मुख्यार्थबोधः यः भवति सः अत्र न सङ्गतः भवति मुख्यार्थबाधः भवति तद्योगतः अग्रे रूढितः प्रयोजनाद्वा अन्यः अर्थः लक्ष्यते अतः अत्र लक्षणव्यापारेण बोधः प्राप्यते इति अंशः इतोपि गेहे शूरः इति कश्चन शब्दः अस्ति गेहे शूरः हिंदी शब्दः कः अस्ति कन्नड भाषायां गाथारूपेण कश्चन प्रयोगः अस्ति मनेली इली हुली ऊरल्लि इली इति प्रयोगः अस्ति वीदिलि हुली इत्येवं प्रयोगः अस्ति आहत्य गेहे शूरः इत्युक्ते गेहे एव प्रकटितशौर्यः न युद्धे युद्धे अथवा बाह्ये बहिः तस्य पराक्रमादिकं नास्ति केवलं स्वस्मिन्नेव स्थले सः पराक्रमते अन्यत्र न प्रवर्तते पराक्रमादिभिः इत्यर्थः इदानीं सहजं भवन्तः चिन्तयन्तु कूपमण्डूकः इति शब्दस्य गेहे शूरः इति शब्दस्य कश्चन अर्थभेदः अस्ति वृत्तिविषये परिशीलयन्ति चेत् अवगम्यते कः भेदः अस्तु अन्य उत्तराणि वृत्तिविषये मया उच्यते अत्र मुख्यार्थबाधः जातः कूपमण्डूकशब्दे कूपमण्डूकस्य प्रकृते उद्दिष्टस्य कोऽपि सम्बन्धः नास्ति न वा अभिधा तत्र अप्रयोजिका लक्षण तदनन्तरं व्यङ्ग्यार्थाः प्रतिभान्ति लक्षणया कः अर्थः लोकज्ञानशून्यः इत्यर्थः प्रतिभाति व्यङ्ग्यार्थमर्यादया सः बाह्यप्रपञ्चं न जानाति व्यवहारकौशलं नास्ति एतादृशाः बहवः अर्थाः व्यङ्ग्यमर्यादया प्रतिभान्ति अनन्तरं गेहे शूरः इत्यत्र गेहे शूरः इत्यर्थः वस्तुतः अस्ति सः शब्दः अथवा अभिधार्थः न गतः अभिधा तत्र वस्तुतः अस्ति अभिधायाः बाधः न जातः किन्तु व्यङ्ग्यार्थाः बहवः सन्ति एतस्य प्रकारद्वयम् अस्माभिः उच्यते लक्षणामूलव्यञ्जन अभिधामूलव्यञ्जन इत्युच्यते एवमेव वाचोयुक्तिषु बोधः एवं मर्यादाद्वयेन क्रियते अभिधामूलव्यञ्जन लक्षणामूलव्यञ्जन इदानीं कश्चन भवति पण्डितं मन्यः इति मुख्यार्थः तत्र अस्ति परन्तु व्यङ्ग्यार्थः कः आत्मनि बहु मन्यते अथवा अहङ्कारवान् एतादृशाः अर्थाः व्यङ्ग्यमर्यादया भान्ति परन्तु तत्र अभिधाप्यस्ति इति हेतोः अभिधामूलव्यञ्जन तत्र लक्षण अकिञ्चित्करी लक्षण न प्रवर्तते किञ्च अत्र कूपमण्डूकः अथवा रामबाणः इत्यादिषु लक्षणमूलव्यञ्जन तावदेव एवमेव पात्रे समितः इति शब्दः अस्ति कथं पात्रे समितः पात्रे समितः इति शब्दः ज्ञायते वा लोके तु प्रयुज्यते कार्यं न कुर्वन्ति भोजने उपस्थितः भवति प्रयोजनकाले उपस्थितः भवति श्रमकाले सः न प्रवर्तते इति अर्थः भोजने उपस्थितः न तु कार्यकाले एव तस्य पात्रे समितः इति एवमेव गेहे बहुलः इति शब्दः अस्ति गृहे व्याढि इति शब्दः कश्चन पात्रे समितादयः इति गणः अस्ति पात्रे समितादयश्च इत्येव सूत्रं तस्मिन् गणे 35 शब्दाः सर्वेपि ईदृशाः सन्ति सर्वेपि पाणिन्यापि ईदृशाः शब्दाः अङ्गीकृताः किञ्च सः गणः आकृतिगणः तेन कारणेन ईदृशाः बहवः शब्दाः तत्र अन्तर्भावयितुं शक्याः किञ्च ते सर्वेपि शब्दाः रुचिराः सन्ति दौर्भाग्यं द्वित्राः शब्दाः प्रसिद्धाः अन्ये न प्रयुज्यन्ते इति अत्र स्थितिः कूपमण्डूकः इत्येव शब्दः प्रयोक्तव्यः इति नास्ति इदानीं HV नागराजराव आचार्याः सन्ति तैः कदाचित् गृहकूपभेकः इति शब्दः प्रयुक्तः ग्रामकूपः अपि भवति एवं गृहकूपः अपि भवति अत्यन्तम् इतोपि सः लोकज्ञानशून्यः इतोपि संकुचितमतिः इत्यादिकं यदि वक्तव्यं तर्हि गृहस्य कूपः चेत् गृहकूपे इतोपि सीमितता
परिमितता तत्र कल्पिता। गृहकूपः केवलम् एकमेव ताम्रभाजनं पश्यति, नाम गृहकूपमण्डूकः एकमेव ताम्रभाजनं पश्यति। ग्रामकूपः चेत् बहूनि ताम्रभाजनानि पश्यति। अतः इतोपि तत्र किं रोमाण्टिसैसेशन् इति उच्यते खलु, तादृशं कर्तव्यं चेत् गृहकूपभेकः इति प्रयोगः अस्ति। एवम् उदपानमण्डूकः इति शब्दः अस्ति, उदकमण्डूकः इति कदाचित् प्रयोगः, अन्ये शब्दाः अपि तत्समाः प्रयोगाः अस्माभिः दृश्यन्ते। प्रायः तत्र नागराजशतके वा क्वचित् अयं तु प्रयोगः अवश्यं कृतः, गृहकूपभेकः इति अस्ति। कूपभेकः इति चेत् कूपमण्डूकः एव, परन्तु गृहकूपभेकः इति गृहशब्दस्य इतोपि स्वारस्यम् अस्माभिः अनुभूयते। तथा एवं किञ्च अग्रे अरण्यरोदनम् इति शब्दः अस्ति। अभिप्रायः कः? निष्प्रयोजनमिति। अरण्ये रोदनेन प्रतिस्पन्दः न लभ्यते। तत्र पशुपक्षिणः अथवा वनगताः वृक्षाः न प्रतिस्पन्दन्ते अथवा अपेक्षितं तत्र प्रत्युत्तरणम् अस्माभिः न प्राप्यते। अतः तत्र या काचित् ईदृशी क्रिया कृता चेत् यदुद्देशेन रोदनं प्रवर्तते तच्छमनाय कोऽपि प्रतिक्रियाविशेषः न प्राप्यते। अतः तत्र क्रियमाणं रोदनं निष्प्रयोजनमेव कल्पयति। एवम् अर्थः। इदं तु अरण्यरोदनं भोः। भासनाटके अरण्यरुदितम् इति प्रयोगः कृतः। इदं तु अरण्यरुदितम्, अरण्यरोदनम्। ईदृशाः शब्दाः बहुत्र लभ्यन्ते, व्याख्यानेष्वपि सन्ति। अग्रिमशब्दः देवानां प्रियः इत्यस्ति। कः अर्थः? इत्युक्ते देवाः अत्र विग्रहरूपेण भवन्ति, लोके एकेपि यं न इच्छन्ति देवाः तमिच्छन्ति इति वा कथञ्चित् समाधानं तत्र लक्ष्यते। देवानां प्रियः, अन्येषां प्रियः सः नास्ति। देवानां प्रिय इति च मूर्खे इति कौमुद्यमस्ति। देवानां प्रियः इत्युक्ते मूर्खार्थे। स तु देवानां प्रियः भोः। अहम् अत्रैव अस्ति चित्रम् इति मन्ये। दौर्भाग्यवशात् बेङ्गलूरुनगरे एकस्य ट्यूशन् सेण्टर् इत्यस्य नाम चन्द्रालेवट् मध्ये गमनकाले देवानां प्रियः ट्यूटोरियल् सेण्टर् इत्येव अस्ति। अहं दूरवाणीं कृतवान्, महाशय अस्य अर्थः अन्यः अस्ति, किमर्थम् एवं स्थापितमिति। ते अधिकं मन्यन्ते अशोकस्य बिरुदमासीत् अतः अस्माभिः स्थापितमिति ते किमपि वदन्ति। वस्तुतः अस्य शब्दस्य अन्यथापि अर्थरीतिरस्ति वा इति द्रष्टव्यं, परन्तु व्याकरणशास्त्रमर्यादया अथवा वाङ्मयमर्यादया तु अवश्यं मूर्खः इत्यर्थः लभ्यते। तत्र ट्यूशन् ये गच्छन्ति तेषां का स्थितिः इति आहत्य किञ्चित् उपक्रमरूपेण काश्चन वाचोयुक्तयः अस्माभिः दृष्टाः। अत्र वाग्दिक्पश्यद्भ्यो युक्तिदण्डहरेषु इत्यनेन त्रयः शब्दाः निष्पद्यन्ते। वाचोयुक्तिः, दिशोदण्डः, पश्यतो हरः इति। वाचोयुक्तिः इत्युक्ते अस्माभिः दृष्टं काचित् युक्तियुक्ता वाक् इति आहत्य कथनेन लभ्यते वाचोयुक्तिः। दिशोदण्डः इत्युक्ते बीसो दोण्णे इत्यर्थे प्रयोक्तुं शक्यते इति अहं चिन्तयामि। सोऽपि शब्दः किञ्चित् विशिष्टः अथवा प्राचीनव्यवहारे अन्यथा आसीद् वा इति द्रष्टव्यं। पश्यतो हरः इति शब्दः अपि सुन्दरः। पश्यन्तम् अनादृत्य हरति, पुरतः एव चौर्यं करोति। तस्य हस्तकौशलं तादृशमिति, हस्तलाघवम् इत्युच्यते। इत्युक्ते पुरतः न ज्ञायते तथा चौर्यं यः करोति तस्मिन् अर्थे प्रयोगः। एवम् अमरे प्रयोगः अस्ति वाचोयुक्तिपटुर्वाग्मी वावधूकोति वक्तरि इत्यस्ति। एवं महाभाष्ये कातर्हि इयं वाचोयुक्तिः पचति भवति पक्ष्यति भवति इति तत्र भूवादयो धातवः इति सूत्रे भाववचनो धातुः क्रियावचनो धातुः इति पक्षद्वयमस्ति। तत्र अयं भाष्यवाक्यविशेषः उपलभ्यते। एवमेव नानाभाषासु अपि वाचोयुक्तीनाम् अभिधानाय शब्दाः सन्ति। मुहावरे इति शब्दः हिन्दीभाषायां, वाक्प्रयोगः इति शब्दः मराठीभाषायां, नुडिगट्टु इति शब्दः कन्नडभाषायां, संस्कृते तावद् वाचोयुक्तिः इति। एवं ईडियम्स् इति आङ्ग्लभाषायां, वाग्धारा इति वङ्गभाषायां, तेलुगुभाषायां नुडिकारमु इति शब्दः अस्ति। प्रायः मातृभाषासु अपि वाचोयुक्तीनां विषये महता प्रमाणेन कार्यं जातम् इति नास्ति। पडेनुडिगळ कोश इति कन्नडभाषायां किञ्चित् उपलभ्यते, परन्तु आङ्ग्लभाषायाम् ईडियम्स् अण्ड् फ्रेजस् इति विषये बहुधा कार्याणि जातानि।
तेषां कोशाः एव उपलभ्यन्ते, परन्तु मातृभाषास्वपि कदाचित् अल्पं दृश्यते। गाथा एवमेव लोकोक्तिः, सूक्तिसङ्ग्रहः, आभाणकग्रन्थाः एतादृशाः केचन लभ्यन्ते, परन्तु इदमित्थमिति विवेकः इतोपि अथवा वाक्प्रकाराः ये सन्ति तेषु इतोपि अध्ययनम् अपेक्षितमित्येव अनुभवः। एतादृशाः प्रयोगाः क्रियन्ते। वाचोयुक्तिरित्येव शब्दः कुतः इति विषये विस्तरेण मम शोधग्रन्थे निरूपितमस्ति। रङ्गनाथशर्मभिः उच्यते अयं शब्दः सर्वात्मना युक्तः अस्ति। गमकम् अथवा वाचोयुक्तिः, वाग्रूढिः, वचोविच्छित्तिः बहवः शब्दाः भवन्ति, परन्तु अर्थकेन्द्रिततया युक्तियुक्ता काचित् वाक् यदि अभिलषिता पदात्मिका कदाचित् वाक्यात्मिका तदा तत्र वाचोयुक्तिरिति शब्दः भवतु इति अभिप्रायः आचार्याणाम्। अग्रे केचन शब्दाः अस्माभिः वस्तुतः शब्दाः एव ज्ञातव्याः, यतः ते एव अस्माभिः प्रयुज्यन्ते। चषकचुम्बनमात्रपरः इति शब्दः अस्ति। आहत्य चषकः एवं भवति, चषके अन्तः पायसं वा पञ्चामृतं वा मदिरा वा भवितुमर्हति। अन्तःसत्त्वं यः न गृह्णाति बहिरेव रमते, चषकचुम्बनमेव यः करोति सः उच्यते चषकचुम्बः अथवा चषकचुम्बनमात्रपरः। अन्तः पञ्चामृतमस्ति अथवा मदिरा वा अस्ति तन्न स्वधते, केवलं बहिरमते, तस्सः उच्यते चषकचुम्बनमात्रपरः इति सः अभिप्रायः। कर्पूरचरितभाणे वत्सराजस्य कर्पूरचरितभाणः तत्र अयं प्रयोगः अस्ति। ईदृशाः शब्दाः पल्लवग्राही एवमेव तलस्पर्शी इत्यत्रापि अस्माभिः दृश्यते। पल्लवग्राही इति शब्दः तत्संवादी शब्दः एव अस्ति। पल्लवग्राही केवलं सः पल्लवानि ग्रहीतुं समर्थः, तद्ग्रहणे सः शीलवान्, परन्तु अन्तःसत्त्वम् अथवा किं मूलं स्प्रष्टुं सः न शक्नोति इति। केचन भवन्ति तरणक्रीडायां तरणस्पर्धायां वा तलं स्पृष्ट्वा ततः सिकताम् आनयन्ति, तेषां ज्ञानं तलस्पर्शि ज्ञानम् इत्युच्यते। तलस्पर्शित्वस्य ज्ञानस्य कोऽपि सम्बन्धः न, तथा तेषां परिश्रमः अस्ति अथवा पाटवम् अस्ति इति तात्पर्यं। तलस्पर्शि ज्ञानम् इत्युच्यते। अत्र स्त्रीत्वविवक्षायां तलस्पर्शिनी अथवा पल्लवग्राहिणी इत्यादि प्रयोगाः प्रयोक्तुं शक्याः। अग्रे च परन्तु ईदृशाः शब्दाः अन्येपि केचन उपलभ्यन्ते। अग्रे कोमे द्वितीयां जिह्वां दास्यति इति प्रयोगः अस्ति। द्वितीया जिह्वा कस्यापि भवति वा? कस्यापि द्वितीया जिह्वा भवति वा? सर्पं परित्यजन्तु, कस्यापि भवति वा? नास्ति। तर्हि अभिधा अनुपपन्ना लक्षणया अस्माभिः द्रष्टव्यम्। अस्य अयम् अभिप्रायः मम पक्षं कः समर्थयते, सपोर्टिव् स्पीकर् इति उच्यते खलु। मया एवं राज्ञी निवेद्यमाने सति, मया एवं राज्ञः पुरस्तात् निवेद्यमाने सति कः मां समर्थयते, मम पक्षं कः ध्वनिगूडिಸುವವರು अथवा सपोर्टिव् स्पीकर् इत्यर्थः अस्ति इति शोधग्रन्थस्य लेखनकाले एतावत् चिन्तनम् आगतं, परन्तु अनन्तरम् अन्यथा अपि अर्थवानं प्राप्तं। किमित्युक्ते अहम् एवं वदामि चेत् तत् लटकमेलके प्रयोगः इति स्मरामि। एवं वदामि चेत् मध्ये कः अन्यथा करिष्यति, कोमे द्वितीयां जिह्वां करिष्यति, कड्डि अल्लाड्सोरु अथवा एतादृशः अर्थः, तथा अर्थः अनन्तरं स्फुरितः, सोऽपि अर्थः कदाचित् भवितुमर्हति। किञ्च ईदृशानां प्रयोगाणां वक्ता कः, पात्रविशेषः कः, पात्रविशेषस्य धर्मः कः अस्ति, तेषाम् आधारेणापि निर्णयनं कर्तव्यम्। भासस्य प्रयोगः पिष्टपेषणमेतावत् छिद्यतामेषा कथा इति दूतवाक्ये इति मन्ये। दुर्योधनस्य पुनः कृष्णस्य संवादः निरन्तरं जायते, परन्तु बहुधा कथिते सत्यपि एषः नाङ्गीचकार दुर्योधनः। पिष्टपेषणमेतावत् छिद्यतामेषा कथा इति प्रयोगः अस्ति। पिष्टस्य पेषणेन लाभः अस्ति वा? पूर्वमेव पिष्टं, पुनः तस्य पेषणेन कोऽपि लाभो नास्ति। अतः पिष्टपेषणं, चर्वितचर्वणम् एवम् एतादृशाः शब्दाः तत्समकक्षे विद्यमानाः शब्दाः। छिद्यतां सोऽपि प्रयोगः सुन्दरः, फ्रेस् इव, छिद्यतामेषा कथा, साक् निल्सु इत्येवम् अर्थे शब्दः लभ्यते। एवं पिष्टस्य पेषणेन न कोऽपि लाभः, एवम् अत्र दूतवाक्ये एव प्रयोगः अस्ति। किञ्च भस्मनिहुतम् इत्यस्ति। भस्मनिहुतं नीर्नल् होम इति कन्नडभाषायां प्रयोगः अस्ति।
परन्तु संस्कृते सः एव शब्दः भस्मनि हुतम् इति प्रयुज्यते। भस्मनि हवनेन कोऽपि लाभः नास्ति। इदं तु भागवते कश्चन श्लोकः अस्ति, यो मां सर्वेषु भूतेषु सन्तमात्मानमीश्वरं हित्वा हि मौढ्यात् भजते भस्मन्येव जुहोति सः इति प्रयोगः अस्ति। सर्वभूतेषु वर्तमानं माम् अविज्ञाय यः अन्यथा आचरति सः भस्मन्येव जुहोति, नाम किं निष्प्रयोजनकेन्द्रितक्रियामेव करोति इत्यर्थः भवति। यो मां सर्वेषु भूतेषु सन्तमात्मानमीश्वरं हित्वा हि मौढ्यात् भजते भस्मन्येव जुहोति सः इति भागवते प्रयोगः अस्ति। एवमेव रामायणाधारिताः केचन प्रयोगाः अत्र इदमेकं ज्ञायताम्, एते प्रयोगाः रामायणे न सन्ति। रामायणदृष्ट्या एते प्रयोगाः वाचोयुक्तित्वेन न, रामायणम् अभितः रामायणम् इमे प्रयोगाः वाचोयुक्तित्वं गताः। इदानीं रामबाणः इत्यस्य अत्यन्तं सामर्थ्यवत्सु मूलकादिसाधनेषु प्रयुज्यते। अस्य अयम् अभिप्रायः, रामबाणः प्रवृत्तश्चेत् यदर्थं सः प्रवर्तितः अवश्यं तल्लक्ष्यम् अथवा तमुद्देशं साधयत्येव। कथञ्चिदपि कदाचिदपि रामबाणस्य निष्प्रयोजनता नास्ति, कदापि नास्ति। तस्मिन् अर्थे सः प्रयोगः अत्र औषधम् इत्यर्थे इलाज् इत्यादीनाम् अर्थे उपयुज्यते खलु, तस्य तादृशं सामर्थ्यम् इत्यर्थः। अथवा अस्य उपायस्य रामबाणत्वं परिकल्पितं चेत् अयम् उपायः अनितरसाधारणः इत्यर्थे प्रयुज्यते। तथा अनन्तरं भगीरथप्रयत्नः अवश्यं बालकाण्डः भवद्भिः पठनीयः। कारणं गङ्गां भुवम् आनेतुं भगीरथेन महान् प्रयत्नः कृतः, अतः भगीरथप्रयत्नः इत्येव उच्यते। गङ्गावतरणम् इति काचित् महती कथैव अस्ति, तत्र तेन तावान् प्रयत्नः कृतः, अतः भगीरथप्रयत्नः इति ईडियोमाटिक् रूपेण सः शब्दः एव भुवम् अवतीर्णः। इदानीमपि कदाचित् ज्येष्ठाः यत्किमपि महत् कार्यं साधयन्ति अथवा युवानः ये केपि महता प्रमाणेन तत् कार्यं साधितम् अथवा बहु परिश्रम्य साधितं चेत् एतैः भगीरथप्रयत्नेन कार्यं साधितम् इति इदानीमपि वदन्ति। सः शब्दः सुन्दरोऽपि। किञ्च इदं दृश्यताम्, इदमेव पदं रामबाणः, भगीरथप्रयत्नः, सुग्रीवाज्ञा, त्रिशङ्कुस्थितिः जपान् मध्ये वदामः चेत् तेषां बोधः भवति वा? उज्बेकिस्तान, कर्गिस्तान, पाकिस्तान, इण्डोनेशिया अथवा अर्जेण्टैना, लावा, जमाता एतादृशदेशेषु वदामः चेत् बोधः भवति वा? अस्माकं संस्कृतिः एतावत्पर्यन्तं सङ्क्रान्ता। इदानीमपि वयम् एतां शब्दावलीम् अवगच्छेम इत्युक्ते रक्ते रक्ते रामायणमस्ति, रक्ते रक्ते अस्मासु धर्मः सङ्क्रान्तः अस्ति, तादृशपात्रविशेषाः अवगताः। कोऽपि तत्र स्वगृहे मन्थरा इति नाम स्थापयति वा? दुर्योधन इति नाम कतीनां भवति? केऽपि न स्थापयन्ति। नाम तथा सदसद्विवेकः परम्परातः सङ्क्रान्तः अस्ति। इदम् अस्माभिः चिन्तनीयम्। अत्र कथापरम्परा एव कारणं। कथायाः नैतिकताबोधने महती भूमिका भवति। अतः भारतीयसंस्कृतिः अत्यन्तं विलक्षणा, अत्यन्तं सुपुष्टा संस्कृतिः। अस्माभिः अवश्यम् अभिमानः अत्र वहनीयः, महान् अभिमानः वहनीयः। कस्यापि भाग्यविशेषस्य कारणतः अस्माभिः अत्र जन्म प्राप्तमिति अवश्यं मन्तव्यम्। एवम् अग्रे त्रिशङ्कुस्थितिः सुग्रीवाज्ञा एवं किं विवेचितपूर्वैव अस्ति वाचोयुक्तिः। एवम् अत्र सुग्रीवाज्ञा किञ्चित् विस्तरं कल्पयितुम् इच्छामि। तत्र किष्किन्धाकाण्डे एकस्य सुग्रीवस्य कथनेन अथवा सुग्रीवस्य एकेन कथनेन सम्पूर्ण भूमण्डलस्य सर्वेपि कपयः समागताः। कथञ्चिदपि सुग्रीवस्य वचनम् उल्लङ्घितुं ते न क्षमन्ते। सुग्रीवस्य कोपः तत्तादृशः, एकवारं तद्वाक्यं प्रयुक्तं चेत् कथञ्चिदपि उल्लङ्घनं कर्तुं नार्हन्ति। एवं बहवः अर्थाः तत्र सन्ति। तेषु अर्थेषु एकः शब्दः सङ्घटितः, सः शब्दः एवं प्रयुज्यते। अवश्यं कन्नडभाषायां तु अस्य प्रयोगः अस्ति। इतरदेशेषु प्रायः अल्पं स्यात् अथवा न स्यादपि। एवं त्रिशङ्कुस्थितिः इत्यस्ति रामायणस्य। धन्यवादः आचार्य। त्रिशङ्कुस्थितिः इति कश्चन प्रयोगः अस्ति। त्रिशङ्कुः इति कश्चन राजा बालकाण्डे सशरीरः स्वर्गं गन्तुम् इच्छति, परन्तु इदं युज्यते वा? लोकविरुद्धं खलु इति वसिष्ठः नाङ्गीचकार। एवमेव तत्पुत्राः अपि एवं यज्ञं कर्तुं नाङ्गीचक्रिरे।
तदनन्तरं किं जातं, त्रिशङ्कुः विश्वामित्रं प्रार्थयते। विश्वामित्रं सम्प्रार्थयमानः सः वदति, अहं सशरीरं स्वर्गं गन्तुम् इच्छामि इति। सः तत्र कथयति, अवश्यं भवतः स्वर्गः सिद्धः इति चिन्तयतु, अवश्यं भवतः स्वर्गमहं कल्पयिष्यामि इति कृत्वा सः प्रयत्नं करोति, इतः प्रेषयति त्रिशङ्कुं। ततः इन्द्रादयः न अङ्गीकुर्वन्ति, ते ततः किम् अधः प्रेषयन्ति, एषः इतः उपरि प्रेषयति, सः मध्ये अस्ति त्रिशङ्कुः, तस्य त्रिशङ्कुस्थितिः इत्युच्यते। न वा इदानीमपि लोके प्रयुज्यते खलु, त्रिशङ्कुस्थितिः इत्येव उच्यते। तत्र त्रिशब्दस्य कोऽपि सम्बन्धः नास्ति, किमपि ट्रैगोनल् अथवा किं त्रिकोण तथा सम्बन्धः नास्ति, मया तथा चिन्तितं। परन्तु त्रिशङ्कु इति एकः राजा, तस्य एषा स्थितिरासीत्। शङ्कराचार्यैः स्वस्तोत्रे प्रयोगः कृतः अस्ति, त्रैशङ्कवीय दशामवाप इति प्रयोगः अस्ति वा एकत्र स्तोत्रे, प्रायः शिवापराध क्षमापण स्तोत्रे वा क्वचिदस्ति, त्रैशङ्कवीय दशामवाप, त्रिशङ्कोः तद्धितप्रयोगः कल्पितः, त्रैशङ्कवीय दशामवाप इति। एवम् उत्तरपौरुषमिति महाभारतस्य एकदेशे पराक्रमः इत्यर्थे। एवमेव रामायणीयाः इदानीम् एताः वाचोयुक्तयः रामायणे प्रयुक्ताः, परन्तु सुन्दराः एते प्रयोगाः सन्ति, दृश्यतां। व्रणे क्षारम् इत्यस्ति, इदानीम् अत्र व्रणः जातः, अत्र उपरि क्षारस्य लेपनेन कथं भवति, इतोपि वर्धते खलु। इदानीं कस्यचित् अत्यन्तं दुःखमस्ति, तदुपरि पुनः अन्यत् किमपि उक्तं चेत् दुःखान्तरं भवति। सहजतया चिन्त्यतां, भरतः अयोध्याम् आगतः, रामादयः गताः सन्ति, दशरथः गतः। इदानीं का स्थितिः इत्युक्ते अत्र दृश्यतां वाचोयुक्तिभूमिका। भरतः अयोध्यां प्रविष्टः, समग्रापि अयोध्या कलाहीना, तत्र सौन्दर्यं नास्ति। सः खेदेन अयोध्यां प्रविष्टः, अन्तःपुरं गच्छति, अनन्तरं मातरं मिलति, तदा काचित् वार्ता ज्ञायते, भवतः पिता गतः, मृतः इत्यर्थे। एकं दुःखम्, अनुक्षणं पृच्छति, रामः कुत्र, रामः वनं गतः इति। पिता मृतः इति एकं दुःखकरं वाक्यं, तदनन्तरं पुनः दुःखकरं वाक्यं किं, रामः वनं गतः। दुःखे दुःखान्तरस्य उत्पत्तिः, गण्डस्योपरि पिटकसंवृत्तः, व्रणे क्षारं, क्षते क्षारं, क्षते क्षारसलिलसेचनम्, इयं वाचोयुक्तिः वाङ्मये अत्यन्तं विलक्षणतया प्रयुक्ता। इत्युक्ते रोमाण्टिसैसेशन् इति वदन्ति खलु, बहु सम्यक् वैभवीकरणं, तथा इयं वाचोयुक्तिः प्रयुक्ता अस्ति। किञ्च अत्र विशेषः अयं व्रणे क्षारसलिलसेकेन इति, इत्युक्ते लवणजलेन, लवणोष्णजलेन अथवा लवणावृत असीनाछेदनम्, एवं बहुधा इयं वाचोयुक्तिः वैभवीकृता अस्ति, द्रष्टुं शक्यते। अनन्तरम् अङ्गारमुपगुह्यस्वं, भरतस्य वाक्यं, यस्मिन् काव्ये मातृनिन्दनमस्ति तत् काव्यं साम्प्रतं जगतः अत्यन्तं मानितं। किं, रामायणकाव्यं, कैकेय्याः निन्दनं, भरतेन कृतं निन्दनं, तर्हि अत्र कः अर्थः, धर्मार्थं भरतः मातरं निनिन्द। अत्र अर्थः मातृनिन्दनमिति न, धर्मविरुद्धं सा आचरितवती इति तावदेव निन्दनम् अत्र दृश्यताम्। उपगुह्यस्वम् इति अस्ति, चेला भवति खलु, जानन्ति वा, शाटिकायाः अन्ते चेला इति किञ्चित् एवं वस्त्रं भवति खलु, तत्र अन्ते किमपि अङ्गारं स्थाप्यते चेत्, अङ्गार किं वद, अङ्गार अस्ति वा, अङ्गारादिकं किम् ओडिया भाषायां वक्तव्यं वा, तदेव अस्ति। अत्र अङ्गारस्य स्थापनं कृत्वा बन्धनं क्रियते चेत् किं भवति, किं भवति, अङ्गारमुपगुह्यस्वं, भरतः मातरं तर्जयमानः अस्ति, सः राजा भवतीम् अङ्गारमुपगुह्यस्वम् इति कथयति। इत्युक्ते स्वचेलायां, चेला इत्यत्र अङ्गारः स्थापितः चेत् स्वयम् अधिकरणमेव दहति, वस्त्रमेव दहति, अत्यन्तं प्रीत्या भवति तेन पालिता। परन्तु इदानीं साक्षात् अधिकरणमेव, राज्यमेव, कुलमेव नाशितवती खलु इति अर्थे सः प्रयोगः कृतः। एतत् सर्वमपि उच्यते चेत् स्वारस्यं न भवति, तस्मिन् अर्थे वाचोयुक्तिः प्रयुज्यते, न वा, तथा। धर्मध्वजः इति कश्चन शब्दः अस्ति, धर्मध्वजः अधार्मिकः इत्यर्थः।
तत्र शङ्कराचार्यैः भगवद्गीतायां षोडशे अध्याये अत्र अन्यदस्ति, वदामि, उदाहरणं वदामि। तत्र दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च इति षोडशे अध्याये अस्ति। तत्र दम्भः इत्यस्य वर्णनकाले धर्मध्वजः इति प्रयोगः प्रयुक्तः अस्ति। रामायणे अत्र किष्किन्धाकाण्डे 17 सर्गे 22 श्लोके धर्मध्वजः इति वालिनः प्रयोगः, रामं प्रति वालिनः प्रयोगः। धर्मध्वजः इत्यस्य कः अर्थः इत्युक्ते ध्वजे ध्वजः भवति खलु, ध्वजः आदौ दृश्यते, रथादिषु सैन्ये वा ध्वजः आदौ दृश्यते, अनन्तरम् अन्ये अवयवाः दृश्यन्ते। अत्रापि तथैव धर्मध्वजः इत्यस्य एषः अभिप्रायः, आदौ दर्शनेन तथा प्रतिभाति धार्मिकः इति, परन्तु अन्तरङ्गे धर्मशीलो नास्ति इत्यर्थः एतेन शब्देन विज्ञायते। एवं जिह्वया बुद्ध्या इति कश्चन प्रयोगः रामायणे लभ्यते। कौटिल्यम्, अत्र कौटिल्यं जिह्वा समा भवति वा, ऋज्वी भवति वा? न भवति खलु। जिह्वा अस्तु अस्थिसहिता वा जिह्वा? नास्ति किल। जिह्वया बुद्ध्या इत्युक्ते कुटिलया बुद्ध्या इत्यर्थः। कुटिलामतिः इत्यर्थः अत्र अभिप्रेत। एवमेव दीर्घसूत्राः इति, विलम्बेन ये कार्यं कुर्वन्ति तेषाम् अभिधानाय शब्दः अस्ति दीर्घसूत्रः इति। दीर्घसूत्री विनश्यति इत्यपि प्रयोगः अस्ति, दीर्घसूत्रः इति शब्दः। इतोपि प्राणिस्वभावादिमूलाः वाचोयुक्तयः काश्चन सन्ति। गोष्ठश्वः इति कश्चन शब्दः अस्ति। स्वस्थानस्थः परान्द्वेष्टि। अत्र गोष्ठे क्वचित् स्थाने स्थितः श्वा भषति खलु, भषति, स्वस्थानस्थः परान्द्वेष्टि इत्यर्थः। अत्रैव स्थित्वा सर्वत्रापि बौ करोति खलु, तथा सः धर्मः अत्र आगतः इति। कमपि जनं तत् स्वभाववन्तं जनं व्यपदेष्टुम् अयं शब्दः उपस्थितः अस्ति। सः गोष्ठश्वः इत्युक्ते अवश्यं सः किञ्चित् दृश्यते खलु, सः गोष्ठश्वः इत्युक्ते अवश्यं सः स्वस्थाने स्थित्वा परान्द्वेष्टि इत्यर्थः अत्र प्रतिभाति। श्वेतकाकीयः इति शब्दः अस्ति। अयं श्वेतकाकीयः इत्युक्ते चेत् अर्थः कः? श्वेतकाकीयः इत्यर्थः भवति। मृच्छकटिके अयं प्रयोगः अस्ति। ईदृशैः श्वेतकाकीयैः राज्ञशासनदूषकैः हन्यन्ते च हतानि च। सामान्याः बहवः हताः हन्यन्ते च हतानि च, अन्येपि हन्यन्ते इति। श्वेतकाकः लोके अस्ति वा? काकः कृष्णः एव खलु, श्वेतकाकः लोके नास्ति। तन्नाम अविद्यमानम् अन्यथाकारं सः वर्णयति अथवा अविद्यमानं प्रख्यापयति इत्याद्यर्थः श्वेतकाकीयः इति। विद्यमानम् अन्यथाकारं कथयति इत्येवम्। एवं वञ्चकः, एवं ईदृशैः श्वेतकाकीयैः इत्यपि कश्चन प्रयोगः अस्ति। काकतालीयम् इति शब्दः अस्ति। इदं किम्? अत्र दुरभिप्रायः नास्ति। काकतालीयम् इत्यत्र वाचोयुक्तयः सर्वदापि निन्दाद्यर्थे एव भवन्ति इति कदाचित् कैश्चित् उक्तं, तथा नास्ति। रामबाणः, सुग्रीवाज्ञा, भगीरथप्रयत्नः अथवा एतादृशाः शब्दाः अत्यन्तं विशिष्टार्थे प्रभवन्ति न वा? अत्रापि दृश्यतां। काकतालीयम् इत्युक्ते आहत्य काचित् शाखा अस्ति, ततः काकः डयितः, तालमपि पतितं, पत्रमिति मन्यतां, तालमपि पतितं। काकडयनस्य पुनः तालपतनस्य कोऽपि सम्बन्धः नास्ति। इदानीं लेखनी पतिता इत्यत्र कारणं किं? मया लेखनी पातिता, कार्यकारणभावः अस्ति न वा? अत्र अहं पातकः, लेखनी पतति न वा? एवमस्ति। अत्र पतति इत्यत्र अर्थः कः? एवं कार्यकारणभावः अस्ति। एवं कार्यकारणभावः, काकः डयितः किञ्च तालं पतितम् इत्यनयोः कार्यकारणभावः नास्ति। यदा यदा काकः डयितः तदा तदा तालानि पतन्ति इति तु नास्ति न वा? अतः काकडयनम् अत्र कारणम् इत्यर्थः नास्ति। एवं जस्ट् आक्सिडेण्ट् इति उच्यते किल, कदाचित् कालसङ्गतिः, तावदेव। इदं काकतालीयं जातम् इत्युक्तं चेत् तस्मिन् क्षणे जातं, कोऽपि सम्बन्धः नास्ति इत्यर्थः उच्यते।
मशकनाशं नष्टः इति कश्चन प्रयोगः अस्ति। कथं? सुभद्रा धनञ्जय अयं प्रयोगः अस्ति। इदानीम् अत्र मशकः भवति चेत् एवं कुर्मः, ईसिलि, कोऽपि परिश्रमः नास्ति, एवं कृतं चेत् मशकः नष्टः खलु। तत्रापि तेन प्रयोगः क्रियते, मशकनाशं नष्टः इत्युक्ते मम पराक्रमः अधिकः इत्यर्थः, तस्य पराक्रमः नास्ति इत्यर्थः। अवगतं? तस्य कोऽपि सामर्थ्यविशेषः नास्ति, अथवा मम पराक्रमः महान्, सः मया मशकनाशं मारितः अथवा मशकनाशं नष्टः इति प्रयोगः भवति, आनुपूर्वी अस्ति। तत्र तथा प्रयोग आहत्य मशकस्य मारणे न तावान् क्लेशः, एवं शत्रुः अपि मारितः इति तत्र अभिप्रायः। अग्रे काकदन्तपरीक्षा भवति वा? काकदन्तपरीक्षा भवति वा? भवद्भिः अत्र नागेशस्य कश्चन ग्रन्थः अस्ति, तद् व्याख्यानरूपः ग्रन्थः अस्ति। तद् ग्रन्थस्य पठनकाले मया अयं शब्दः प्राप्तः, इयन्तु काकदन्तपरीक्षा नाम निष्प्रयोजनम् इत्यर्थः। काकदन्तपरीक्षा न्यायेन इत्यपि कदाचित् स्यात्। एवं काकदन्तपरीक्षा इत्युच्यते। अग्रे च गजस्नानम् इति प्रयोगः। गजस्नानं श्रुतं वा? किं भवति? मृत्तिकां पुनः मृत्तिकाम् उपरि स्थापयन्ति, तद् रामायणे मुकुन्दमालायामपि अस्ति, रामायणेपि अस्ति। विभीषणः अपि इदमेव कथयति रावणं प्रति, प्रायः सर्वात्मना पूजादिकं धर्मादिकम् आचर्यते, परन्तु अन्ते मलिनमतिरेव अस्ति, तथा भवतः अथवा इन्द्रजितं वा, तत्र प्रयोगः युद्धकाण्डे अस्ति। अत्र मुकुन्दमालायाः शब्दः आम्नायाभ्यसनान्यरण्यरुदितम्। अस्मिन् श्लोके बहूनि वाचोयुक्तिपदानि सन्ति, परिशील्यताम्। आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहं मेदच्छेदफलानि पूर्णविधयः सर्वं हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिं विजयते देवः स नारायणः इत्यस्ति। अभिप्रायः सुलभः। भगवतः स्मरणं विना यावान् वा वेदाभ्यासः क्रियतां तदेव अस्ति। आम्नायाभ्यसनानि अरण्यरुदितं। भगवान् उद्देशे नास्ति चेत् यत्किमपि आचर्यतां तत्सर्वमपि अरण्यरुदितं। वेदव्रतान्यन्वहं मेदच्छेदफलानि, यागार्थं यत्सर्वं क्रियते तत्सर्वमपि मेदच्छेदफलानि पूर्णविधयः सर्वं हुतं भस्मनि। भगवान् मनसि नास्ति चेत्, भगवान् उद्देशे नास्ति चेत्, लक्ष्ये नास्ति चेत्, तत्केन्द्रिततया कर्म न प्रवर्तते चेत् सर्वं हुतं भस्मनि। तीर्थानाम् अवगाहनानि, तीर्थेषु अवगाहनं क्रियते, मज्जनं क्रियते खलु, तत्सर्वमपि गजस्नानं विना विना यत्पदद्वन्द्वाम्भोरुह संस्मृतिं विजयते देवः स नारायणः। मुकुन्दमाला इति ग्रन्थः कुलशेखर आಳ್वार् महाशयेन रचितः, अत्यन्तं पूज्यः ग्रन्थः। प्रायः 48 श्लोकाः तत्र सन्ति। सर्वेपि श्लोकाः भक्तिसम्पूर्णाः श्लोकाः, अवश्यं पठन्तु। इदानीं गच्छन्ति चेत् भोजनाभ्यन्तरे पठितुं शक्यते। मुकुन्दमाला तत्र अन्विष्यतां, सुन्दरः, सर्वेपि श्लोकाः सरलाः सन्ति। तथा अग्रे एषः प्रयोगः अस्माभिरपि प्रयुज्यते, तदर्थं शास्त्रीयप्रमाणम् अथवा वाङ्मयप्रमाणं। नास्मि यौगन्धरायणः खलु, अहमेव न इत्युच्यते। अहमिदं कार्यं न साधयामि चेत्, अहं तं न मारयामि चेत् अहम् उमामहेश्वरः एव न इत्युच्यते किल। अहं न वदामि, एवम् उच्यते खलु, सर्वेपि वदन्ति अहमेव नाहम् उमामहेश्वरः। रामेणापि प्रयोगः कृतः, अग्रे अस्ति चेत् दर्शयामि। अत्र नास्मि यौगन्धरायणः इति प्रयोगः अस्ति। नास्मि यौगन्धरायणः इत्यस्य अयम् अभिप्रायः। यौगन्धरायण नाटकं ज्ञायते वा? प्रतिज्ञा यौगन्धरायणं भासस्य सुन्दरं नाटकं। प्रतिज्ञा यौगन्धरायणे कथम् इत्युक्ते, आहत्य वासवदत्तायाः न तत्र वीणा, पुनः गजः, एतेषां सर्वेषामपि मोचनं कर्तव्यं। तस्मिन् काले यौगन्धरायणेन प्रतिज्ञात्रयं क्रियते, तदर्थमेव प्रतिज्ञा यौगन्धरायणम् इति द्रूपकस्य नामाङ्कितं जातं। तदा तेन प्रयुज्यते, यदि शत्रुबलग्रस्तः राहुणा चन्द्रमा इव मोचयामि न राजानं नास्मि यौगन्धरायणः इति प्रयोगः। राजानमहं न मोचयामि चेत् अहं यौगन्धरायणः एव नास्मि। प्रतिज्ञा तेन तथा कृता। एवमेव यदि ताञ्चैव तञ्चैव ताञ्चैवायत लोचनां नाहरामि नृपञ्चैव नास्मि यौगन्धरायणः
तेन प्रयोगः क्रियते। अवश्यं पठ्यतां, योगन्धरायणग्रन्थः पठ्यताम्। एवमेव रामोद्विर्नाभिभाषते, अयं प्रसङ्गः स्मर्यते वा? वस्तुतः रामायणे अयोध्याकाण्डे आदौ मन्थरया मोहिता कैकेयी, दशरथेन सह अपि तत् सम्भाषणं जातम्। अनन्तरम् इतः परं भवता वनं गन्तव्यं, भरतः अत्र मेदिनीं निर्वहति इति यत् कथनमस्ति तत् कथनीयं। वस्तुतः दशरथेन न कथितम्। कोपागारे हीनचेतनः दशरथः पतितः, रामः भवनम् आजगाम, भवतः पितुः अयम् आशयः इति सा कथयति कैकेयी। कैकेयी कथयति, तत्काले एवं प्रयोगः अस्ति। कैकेयी पृच्छति, भवान् वचनं शृणोति खलु, कथमपि धर्माद् न विचलति खलु, सर्वमपि पृच्छति। तदा रामस्य वाक्यमस्ति, किं पतेयमपि पावके, अर्णवेषु अहं पतेयं, सर्वमपि कथयति। धर्माद् विचलितः न भवामि। तदा अयं प्रयोगः अस्ति, रामोद्विर्नाभिभाषते। रामस्य द्विजिह्वा नास्ति। रामोद्विर्नाभि, रामः यद्भाषते तदेव आचरति। रामस्य वचनमन्यत् कर्म अन्यदिति नास्ति। पद्यं जानन्ति वा? मनस्येकं वचस्येकं कर्मण्येकं महात्मनां, मनस्यन्यद् वचस्यन्यत् कर्मण्यन्यत् दुरात्मनाम् इति प्रयोगः अस्ति। तादृशानां श्लोकानां मूलपोषकाः इमे शब्दाः भवन्ति। अग्रे च अद्यापि धरते भीमः इति प्रयोगः आत्मनः बलप्रतिपादनादिकम् अत्र ज्ञायते। स्थानं कुत्र इति स्मरणीयम्। अद्यापि धरते भीमः। सर्वेपि किं चिन्तितवन्तः, पाण्डवाः न सन्ति, ममैव साम्राज्यम् इति यदा चिन्तितं, तदा यदा रोषः समागतः तदा कथयति, धरते इत्युक्ते प्राणान् धरति इत्यर्थः। इदानीमपि जीवति, भीमसत्त्वमस्ति, भीमः न गतः इति वक्तुमयं प्रयोगः अस्ति। अद्यापि धरते भीमः। ईदृशाः शब्दाः कथासु प्रयुक्ताः चेत् भवतां कथाः अत्यन्तं हृदयङ्गमाः भवन्ति। अवश्यं प्रयोगाः कर्तव्याः। अग्रे च इदमस्ति, इदं प्रयुञ्ज्महे वयमपि। लिख्यताम् अद्यतनो दिवसः उच्यते वा न वा? एतद् डेट् भवान् लिखित्वा स्थापयतु। एक्साक्ट् अनुवादः करणीयः चेत् तत्र स्थापयतु, पश्यामः इति वदन्ति किल। यदा आत्मप्राकर्ष्यं निरूप्यते तदा प्रयोगः। लिख्यताम् अद्यतनो दिवसः, पश्यामः इत्येवमर्थे नाटकेषु भवति, तथा प्रयोगः। किञ्च अग्रे अन्तिमदिनेषु सन्ति, तेषाम् अकस्मात् जीवः गतः भविष्यति इति स्थितौ ते दिनानि गणयन्ति इति प्रयोगः क्रियते। एवमेव ಅವ್ರ ದಿನ ಎಣಿಸ್ತಾ ಇದ್ದಾರೆ ಪ್ರಯೋಗः अस्ति, कन्नडभाषायां तु अस्ति। एवम् अत्रापि कथं प्रयोगः हिंदी भाषायां? दिन गिन रहा है। परन्तु इदमेव प्रयोगकरणम् अन्यथा अपि अस्ति। शत्रुः कथयति चेत् अथवा कश्चित् वीरः कमपि शत्रुं कथयति चेत् गणयस्व दिनानि इत्यर्थे कः अर्थः? आत्मनः प्रकर्षता। गणयस्व दिनानि इत्युक्ते भवतः वियोगकालः समागतः इत्यर्थः, प्राणोत्क्रमणकालः सन्निहितः इति। गणयस्व दिनानि एकचक्रे भीमस्य कथनं, तत्र आत्मगतम् आवेगम् उद्वममानः इति प्रयोगः। दुर्योधनं निन्दति, तदा अयं प्रयोगः। दुर्योधनं निन्दितुं प्रयोगः, गणयस्व दिनानि इति प्रयोगः। इत्युक्ते ईदृशाः वाचोयुक्तयः स्वीकृताः सर्वकालेषु अपि प्रयोक्तुं शक्याः वाचोयुक्तयः। इदानीं नास्मि योगन्धरायणः इति यद्यपि तत्कालस्य, परन्तु प्रयोगशैली आश्रयितुं शक्यते। नाहम् उमामहेश्वरः, न अहमेव न, इदं कार्यं न साधयामि चेत् अहमेव न इत्यर्थे प्रयोक्तुं शक्यते। एतादृशाः शब्दाः स्वयं प्रयोक्तुं शक्याः इति। एवमेव शास्त्रकर्तृभिः अपि वाचोयुक्तयः स्वव्याख्यानेषु प्रयुक्ताः। एकम् उदाहरणं दृश्यताम्। तत्र पूर्वनिपातविधिविषये तत्र बालमनोरमा व्याख्याकारः यदा पूर्वपक्षस्य निन्दनं करोति तदा प्रयोगः अस्ति, अभित्तिचित्रायितम् इति प्रयोगः अस्ति। पूर्वपक्षस्य अभित्तिचित्रायितम् इति पूर्वपक्षस्य महद्वैभवं कल्पितम्। एवमस्ति, एवं तन्त्राणि सन्ति, एतत् सर्वकारणतः इदं न भवति इति तत्र उच्यते। तदा मूल आधारः दृढः नास्ति पूर्वपक्षे इति वक्तुम् एवं प्रयोगः कृतः अस्ति, अभित्तिचित्रायितम् इति।
चित्ररचना कृता भित्तिरेव नास्ति चेत् कथम्? पूर्वपक्षस्य बलम् ईदृशं बलम् इति वाचोयुक्त्या साक्षात् कौमुद्यामेव अस्ति, बालमनोरमायाम् अस्ति, अभित्तिचित्रायितम् इति प्रयोगः क्रियते। पूर्वपक्षस्य दृढः आधारः यदा न भवति तदा अयं पूर्वपक्षः अभित्तिचित्रायितः इति प्रयोगः क्रियते। एवमेव पाणावामलकम् इति प्रयोगः रामायणे महर्षिभिः वाल्मीकि महाभागैः प्रयुक्तः प्रथमः वाचोयुक्तिशब्दः इत्युक्ते पाणावामलकं यथा इति शब्दः अस्ति। इत्युक्ते अत्र आमलकं जानन्ति वा? आमलकम् आम्ला किम् इति वदन्ति खलु। अत्र आमलकम् अस्ति चेत् स्थापितं चेत् पूर्णतः ग्रहीतुं शक्यते न वा? आमलकं हस्तगतं यत्किमपि कर्तुं शक्यं, क्षेप्तुं शक्यते, किं मर्दितुं शक्यते, चूर्णीकर्तुं शक्यते, सर्वात्मना अधिकारः प्राप्तः न वा? अत्र आमलकम् अस्ति चेत् सर्वतः अपि आमलकं द्रष्टुं शक्यते, इतः ततः सर्वतः अपि अस्मद्हस्तगतः आमलकफलविशेषः। एवमेव वाल्मीकिमहर्षेः रामायणरचनात् प्राक् रामायणे रामचरिते कीदृशं सामर्थ्यम् अवाप्तमासीत्? पाणावामलकं यथा, पाणावामलकं यथा तथा सामर्थ्यं समग्र रामकथायां तादृशं सामर्थ्यम् अवाप्तमासीत्। ते तथा तत्र अधिकारवन्तः आसन् वाल्मीकिमहर्षयः। तदेव उच्यते पाणावामलकं यथा। इदं करतलामलकम् इति कन्नडभाषया प्रयोगः क्रियते। हस्तामलकम् इति प्रयोगः अस्ति। करतलामलकम् अस्ति वा? मध्यभारते वा? मध्यभारते। एवं करतलामलकम् इति शब्दः। एवमेव इदमेव पदं भोजराजः, इदानीं रामायणं यथा वर्तते तद्वदेव भोजराजेन चम्पूरामायणमपि रचितं किल। चम्पूरामायणे इदमेव स्थानं निर्वोढुं भोजराजेन किं कृतं? तत्र तु अनुष्टुप् छन्दः, भोजराजेन मालिनीवृत्तमाश्रितं, तेन अन्यथा अनुवादः कृतः। वाचोयुक्तीनां अनुकथनं सुन्दरमस्ति। करबदरसमानं, बदरीफलम् इत्यपि उच्यते। करबदरसमानं, करे बदरम् अस्ति चेत् यथा तथा, पाणावामलकं यथा। करबदरसमानं प्रेक्ष्य दृष्ट्वा प्रतीच्य इति कश्चित् श्लोकविशेषः तत्र अस्ति। किञ्च आस्तां तावत् इति कश्चन प्रयोगः अस्ति। गतजलसेतुबन्धप्रायेण रामचन्द्रबुधेन्द्रः व्याख्याकारः, चम्पूरामायणस्य व्याख्याकारः रामचन्द्रबुधेन्द्राचार्यः अत्यन्तं सुन्दरं व्याख्यानम् अवश्यं पठ्यताम्। एकं मध्ये निवेदनं क्रियते। इदानीं यः भाषास्तरः भवद्भिः प्राप्तः, इतः परं किं करणीयम् इत्युक्ते चम्पूरामायणम् अथवा रघुवंशकाव्यं तादृशकाव्यानि पठनीयानि, विशेषतः व्याख्यानं पठनीयम्। यतः इदानीं यत् प्राप्तमस्ति तस्य पोषणं कर्तव्यं चेत् व्याख्यानानि पठनीयानि। महता प्रमाणेन भाषाव्युत्पत्तिः, शास्त्रव्युत्पत्तिः, काव्यव्युत्पत्तिः, वाङ्मयव्युत्पत्तिः लभ्यते। सा व्युत्पत्तिः लभ्यते चेत् अवश्यं भवन्तः स्वातन्त्र्येण कवयितुम् अर्हिष्यन्ति। तत् प्राप्तये व्याख्यानानि पठ्यन्ताम् इति निवेदनम्। अत्र गतजलसेतुबन्धप्रायेण इत्यस्ति। रैल् होद्मेल् टिकेट् तगोण्ड्रु इति उच्यते किल कन्नडभाषायां। रैल् यानं गतम् अनन्तरं चिटिका स्वीक्रियते चेत् लाभः अस्ति वा? नास्ति खलु। इदानीं कश्चन तटाकः अस्ति अथवा काचित् नदी, ग्रीष्मकाले सा तु जीर्णा भवति, तदा सेतुनिर्माणेन लाभः कोऽपि अस्ति वा? स्वयमेव क्रान्तुं शक्यते न वा? किमस्ति? आमां तत्र गड्डक् बेङ्कि बिद्दाग बावि तोडुद्रु इति श्मश्रु। अत्र यदा अग्निः ज्वलति तदा कूपखननं क्रियते इति, तेन कोऽपि लाभः नास्ति इति। एवम् आस्तां तावत् इत्यपि, अत्र आस्तां तावत् इति एकं फ्रेस् इव बहुधा प्रयोक्तव्यं भवति। कथासु अपि आस्तां तावत् इर्लि बिडु इति रहने दो इति उच्यते किल। सम्यक् अस्ति शब्दः, रहने दो इत्येवम् उच्यते खलु। आस्तां तावत् भवतु नाम किं तेन। एवम् अर्थेषु ईदृशाः शब्दाः भवद्भिः अभ्यसनीयाः। कथा तेन रुचिरा भवति। कथा बहवः इदं जानन्ति वा? तेषां कथासंविधानं कीदृशमिति कदाचित् न ज्ञायते, परन्तु तेषां भाषा सुन्दरी भोः, अवश्यं तेषां भाषामहं स्वदितुं तेषां पुस्तकानि पठामि इति वदन्ति वा न वा? वदन्ति खलु। अतः भाषा अपि सुन्दरी भवेत्। तदर्थं भाषागतशब्दाः, तत्र वाचोयुक्तयः, शैली, एतत् सर्वमपि।
अनन्तरं काननचन्द्रिका इत्यस्ति, अरण्यरोदनमिव अत्रापि। कानने चन्द्रिकया कोऽपि लाभः अस्ति वा? काननचन्द्रिका भोजराजस्यैव प्रयोगः अस्ति। कान्तिं काननचन्द्रिका समदृशां किं निर्ममे निर्ममे इति प्रयोगः शूर्पणखायाः वर्णनकाले अस्ति। शूर्पणखा एव कथयति, एतादृशं रामं यः मया न प्राप्यमाणः अस्ति रामः, तादृशं रामं सः ब्रह्मा कुतो वा निर्ममे? सः सुन्दरः, किं पुंसां मोहनरूपाय इत्येव रामस्य कथनं। तादृशः रामः मया न प्राप्यमाणः, कान्तिं रामं प्रायः काननचन्द्रिका समदृशं किं निर्ममे निर्ममे इति प्रयोगः। एवमेव कर्णे जपः, जानन्ति वा? फिटिङ्ग् किं वदन्ति हिन्दीभाषायां? अस्ति वा? इदं तु संस्कृते आवाङ्मयम्, अत्र प्रसिद्धमेव। आवाङ्मयं यदि विग्रहवाक्यं क्रियते आवाङ्मयात् इति प्रयोगः। अत्र आवाङ्मयम्। कर्णे जपः, कौमुद्याम् अमरे च प्रयोगः अस्ति। एवं पिष्टपेशं पेषितः, पूर्वमेकः शब्दः चर्चितः, पिष्टपेषणं, चर्वितचर्वणं, परन्तु अयं प्रयोगः भिन्नः, तस्मात् भिन्नः। पिष्टपेशं पेषितः, भीमस्य क्रिया अत्र वर्ण्यते एकचक्रनाटके। सः पिष्टपेशं राक्षसं, तत्र यः बकासुरः आसीत् तं राक्षसं पिष्टपेशं सम्यक् तं ताडितवान् इत्यर्थे। इदानीं पात्रे पिष्टं सर्वात्मना एवं क्रियते खलु, नादोदु इत्यादिकम् उच्यते, तथा तं स्वीकृत्य राक्षसं पिष्टपेशं पेषितः इति प्रयोगः। ईदृशाः प्रयोगाः अभिजातवाङ्मये उपलभ्यन्ते। ते प्रयोगाः भवतां कथाशैलीं स्वरसयन्ति, तदा प्रयोक्तव्यम्। शूर्पणखा सिद्धिम् अभजत इति प्रयोगः। तत्र चम्पूरामायणे अन्ते अन्यापि काचित् राक्षसी आगता, तस्याः अपि राक्षस्याः नासिकाच्छेदः कृतः। कदलीलावमलूयत इति सुन्दरः प्रयोगः तत्र अस्ति। तदा सापि शूर्पणखा सिद्धिम् अभजत इति प्रयोगः अस्ति। शूर्पणखायाः यथा नासिकाच्छेदः जातः, तद्वत् सापि नासिकाच्छेदं प्राप्तवती इत्यर्थे शूर्पणखा सिद्धिम् अभजत इति प्रयोगः अस्ति। ईदृशाः प्रयोगाः कर्तुं शक्यन्ते। अत्यन्तं सुन्दरतया गुरूणां यादृशं पाण्डित्यम् अस्ति तादृशमेव केनचित् अवाप्तं चेत् पासिटिव्लि अपि प्रयोगः शक्यते। गुरुसिद्धिम् अविन्दत् इत्येवं प्रयोगः शक्यते। एवं प्रथमशब्दः दृश्यताम्, अन्यतो दृष्टिं प्रेरयति। इदानीं सम्भाषणं परिवर्तते। मम माधवस्य आवयोः भाषणकाले तेन अथवा मया वा किञ्चित् अन्यतः मुखं कृतं चेत् अर्थः कः? तत्र इच्छा नास्ति, अथवा सम्भाषणे अहं विमुखः भवामि अथवा सः तथा करोति इत्यर्थः भवति। इच्छा नास्ति। लक्ष्मीस्वयंवर समवकारः इति ग्रन्थः, तत्र अयं प्रयोगः अस्ति। अन्यतो दृष्टिं प्रेरयति नाम तत्र प्रकृतसन्दर्भे इच्छां सः वारयति, किञ्च अन्यत्र सः आत्मानं प्रवर्तयति इत्यर्थः। एवं आकाशमालिङ्गति युज्यते वा? आकाशमालिङ्गति भवति वा? न कथञ्चिदपि भवति, अतः न शक्यते। अविवेककर्माणि ये कुर्वन्ति तत्र अयं प्रयोगः। भोः स तु आकाशमालिङ्गति भोः इत्युक्तं चेत् अविवेक्तकर्म इदं तेन क्रियते इति। इदानीम् अन्यदेकं कदलीभञ्जं बभञ्ज इति प्रयोगः अस्ति। शृङ्गारगङ्गाधरग्रन्थे अस्ति कदलीभञ्जं बभञ्ज इति। इदानीं द्वित्रा नमुल् प्रत्ययः इति कश्चन प्रत्ययः अस्ति। नमुल् मशकनाशं नष्टः, कदलीभञ्जं बभञ्ज, एवं पिष्टपेशं पेषितः, अजकनाशं नष्टः, एवं प्रयोगाः सन्ति। ईदृशाः शब्दाः अत्यन्तं रुचिराः भवन्ति। इमे शब्दाः अवश्यं बहुषु धातुषु, प्रायः सर्वेषु धातुषु कर्तुं शक्याः। अनुप्रयोगनियमः अवगन्तव्यः। इदम् अवगतं चेत् बहु सम्यक् अस्माभिः भाषायां स्वरसतया प्रयोक्तुं शक्यते। तदेव अत्र अस्ति कदलीभञ्जं बभञ्ज। कदली अस्ति, कदलीसस्यं, यथा कदली भज्यते तथा शत्रुं सः बभञ्ज। उपमाने अत्र प्रत्ययः कदलीभञ्जं बभञ्ज। इदानीम् अत्रैव किञ्चित् परिवर्तनं करोमि। कदली यथा भज्यते तथा एषः शत्रुं बभञ्ज इति प्रयोगः। गजभञ्जं बभञ्ज इत्युक्ते गजः यथा भञ्जनं करोति तथा कर्तरि उपमाने।
कर्मणि उपमाने कर्तरि उपमाने तथा भवति। गजभञ्जं बभञ्ज एवम्। इदानीं घृतनिधायं निहितम् इति प्रयोगः अस्ति। इदानीं सः लेखनीं घृतनिधायं निहितवान् इत्यस्य अर्थः कः? घृतं यथा रक्ष्यते तथा लेखनीं सः रक्षति इत्यर्थः। घृतनिधायम् एवं प्रयोगाः सन्ति। एवं लालाटिकः इत्यस्ति। पुरतः प्रभुः उपविष्टः, प्रभोः ललाटमेव यः पश्यति सः लालाटिकः, ललाटः। कः अर्थः? कामपि अपेक्षां करोति, प्रभुः किमपि पूरयतु इति काङ्क्षति इत्यर्थे लालाटिकः। अग्रे इतोपि कश्चन शब्दः अस्ति कौक्कुटिकः इति। केवलं तावन्तमेव स्थानम् आवृणोति, अन्यत्र किञ्चिदपि मुट्टिस्ಕೊಳ್ಳಲ್ಲ इत्यादि शब्दाः भवन्ति किल। भिक्षुकार्थे सः प्रयोगः अस्ति। तस्मिन् तत्र अत्यन्तं सङ्कुचितस्थाने केवलं लघ्वाकारकस्थाने यः पदस्थापनादिकं करोति सः कौक्कुटिकः इति प्रयोगः क्रियते। अग्रे च पीठमर्दः इत्यस्ति। पीठमर्दः इत्युक्ते एवं यः आनन्देन टैम् पास् करोति सः पीठमर्दः, कार्यं न करोति। किञ्च एषः ईदृशः अन्तःपुरे भवति, राज्ञां सह प्रीतिपात्रं भवति, आहत्य स्नेहं सर्वं सम्पादितवान्। आमाम् आम्, पात्रत्रयं वस्तुतः। पीठमर्दः अपि तत्र अन्यतमः पात्रविशेषः। किञ्च वाचोयुक्तित्वेन अपि अस्ति। इदानीं तत्र कालिदासस्य नाटके एवं प्रयोगः अस्ति, इमे मयूराः पीठमर्दभावं वहन्ति इति प्रयोगः अस्ति। इत्युक्ते एते कार्यं न कुर्वन्ति, आनन्देन विहरन्तः भवन्ति इत्यर्थः। पीठमर्दभावं वहन्ति इति प्रयोगः। अग्रे च इदं सर्वभारतीयभाषासु अपि उपलभ्यते, दृश्यताम्। पंचवराटिकाः अपि नया पैसा सिगल्ल, कौडे कासन् किम्मत्तु इल्ल, कौडी बि इति प्रयोगः सर्वभारतीयभाषासु अस्ति खलु। इदानीं तदा व्यवहारे नाणकत्वेन वराटिकाः प्रयुज्यन्ते स्म। वराटिकाः कौडी किं वदन्ति, वराटिकाः प्रयुज्यन्ते स्म। तदेव अत्र अस्ति, पञ्चवराटिकाः अपि न लभ्यन्ते। पञ्चवराटिका कौडे कासन् किम्मत्तु इल्ल इति प्रयोगः क्रियते। ईदृशस्थानेषु अन्यप्रयोगः कर्तुं न शक्यन्ते। कथालेखनं यदा क्रियते ईदृशाः प्रयोगाः स्वयं करणीयाः भवन्ति, किञ्च अत्यन्तं रुचिराः। इमे प्रयोगाः अन्यत्रापि सन्ति, भर्तृहरेः अपि सन्ति, अन्य दानकेलिकौमुद्यामपि प्रयोगः अस्ति। कपर्दमपि काणं ते दुरापं। कपर्द इत्युक्ते वराटिकाः एव। कपर्दमपि काणं, कौडे कासु सिगल्ल इत्यर्थे। दुरापं कपर्दमपि काणन्ते दुरापम् इति प्रयोगः। एवमेव भर्तृहरेः वैराग्यशतकेपि प्रयोगः अस्ति। वैराग्यशतके कदाचित् स्मृत्वा वदामि। एवं पञ्चवराटिकाः अपि न लभ्यन्ते इति। प्राप्तः काणवराटकोऽपि न मया तृष्णे सकामा भव इति भर्तृहरेः प्रयोगः। काणवराटकोऽपि मया न प्राप्तः, किञ्चिदपि तत्र फलं न प्राप्तं, तृष्णे नाम इच्छां प्रति आशां प्रति कथयति, तृष्णे सकामा भव इतोपि त्वं जीवसि इत्यर्थः। प्राप्तः काणवराटकोऽपि न मया तृष्णे सकामा भव इति प्रयोगः। एवं कण्टकीतरुः आम्रवणेषु इति प्रयोगः अस्ति। कण्टकीतरुः अत्यन्तं सज्जनाः अथवा समान धर्मं ये वहन्ति तादृशाः सन्ति, मध्ये कश्चन अन्यविधः जनः अस्ति चेत् तत्र एषः प्रयोगः क्रियते। आम्रवणेषु कण्टकीतरुः, विषवल्लरी काचिदस्ति चेत् उत्तमा कक्षा, बहूनाम् अध्यापकानाम् एषः अनुभवः भवति। आ बैच इति वदन्ति, तद् बैच इति वदन्ति खलु, तेषां गणः बहु सम्यक् आसीत्, परन्तु तस्मिन् गणे सः कश्चन द्वितीयस्थाने उपविशति स्म, सः केवलं मूर्खः आसीत् अथवा अत्यन्तं कोलाहलं करोति स्म, एतादृशं वदन्ति खलु। तदा एवं प्रयोगः शक्यते। कथम् इत्युक्ते आम्रवणेषु कण्टकीतरुः। मृच्छकटिकेपि एतादृशः प्रयोगः अस्ति। तत्र विषवल्लरी इति प्रयोगः अस्ति। आम्रवणे कण्टकीतरुः, अत्यन्तं कण्टकावृता तरुः कश्चन अस्ति चेत् किं तत् सुन्दरं नास्ति किल, तथा अभिप्रायः। एवं सुन्दराः शब्दाः अस्माभिः प्राप्ताः सन्ति, प्राप्तव्याः सन्ति, किञ्च ते प्रयोक्तव्याः। इदानीं समुद्रवृष्टिः इति कश्चन शब्दः अस्ति। समुद्रवृष्टिः इत्यस्य अर्थः कः? न
निष्प्रयोजनमित्येव अर्थः। एकः श्लोकः स्मर्यते वा? वृथा वृष्टिः समुद्रेषु, वृथा तृप्तस्य भोजनं, वृथा दानं समर्थस्य, वृथा दीपः दिवापि च इत्यस्ति। एतस्य श्लोकस्य अर्थः ज्ञातः। समुद्रवृष्टिः इति शब्दः अस्ति, कथं प्रयोगः? यदि भवद्भिः न प्रयुज्यते, मया उक्तं सर्वमपि समुद्रवृष्टिः न वा? तथा आहत्य इदं सर्वमपि सार्थकं भवतु, भवद्भिः इदं सर्वमपि प्रयुज्यताम् इति मम आशयः। किञ्च अन्यत् किमपि अत्र दर्शयितुम् इष्यते। एतस्य निरूपणस्य विश्वसंस्कृतसम्मेलने मङ्गळूरु नगरे पुरस्कारोऽपि जातः आसीत्, भाषाशैलीशास्त्रमिति। तस्य अत्र निवेदनं क्रियते किञ्चिदिव। वयं बहुधा प्रयोगान् कुर्मः। महोदयेनापि उक्तं कथाविकासः, कल्पनाविकासः, बहवः अंशाः आगताः, किन्तु इदम् अस्माभिः चिन्तनीयं, प्रयोगकाले वाक्यानि कथं सुन्दराणि भवन्ति न वा? वाक्यानि कथं, ते शब्दाः, वाचोयुक्तीनां निवेशः इति एकः अंशः, परन्तु तावदेव न, प्रयोगशैली अस्माभिः द्रष्टव्या। तत् किमिति स्वयं दर्शयामि, भवद्भिः दृश्यताम्। अस्तु, एवं बहवः भाषायाः अध्ययनक्षेत्रविशेषाः सन्ति। भाषाशैलीशास्त्रं, भाषासौन्दर्यशास्त्रं, भाषाप्रयोगविज्ञानं, भाषाध्ययनशाखाः, वाचोयुक्तिः, संख्या, बहवः अंशाः सन्ति। तेषाम् अध्ययनं कर्तव्यं, परन्तु साम्प्रतं भाषाशैलीशास्त्रमेव। इदं केवलं अत्र दृष्टिः प्रसार्यतां। सुभाषितं, प्रहेलिका, गमकं, तन्त्रोक्तिः, तन्त्रयुक्तिः, आभाणकं, वाचोयुक्तिः, वचोविच्छित्तिः, चाटोक्तिः, समासपदपद्धतिः, व्यस्तपदप्रयोगः, लौकिकन्यायाः, शास्त्रीयन्यायाः, निपातनानि, प्रसिद्धरूपकाणि, गाथा, अभियुक्तोक्तिः, प्रौढिः, आप्तवाक्यं, शिष्टप्रयोगः, काकुः, वाग्रूढिः, नाराशंसी, पुनः ब्रह्मोद्यमित्यपि अस्ति, आर्षप्रयोगः, भर्त्सनानि। एवं बहवः शब्दाः सन्ति। एतेषां सर्वेषां विषये अस्माकं किञ्चिदेव ज्ञानम् अपेक्षितम्। इदं सर्वं मातृभाषायां प्रयुज्यते, बहुधा प्रयुज्यते, संस्कृतेनापि प्रयोक्तव्यम्। एकं वाक्यम् अत्र आचार्यैः यदा आहूतम्, अत्यन्तम् इष्ट्वा प्रीत्या अहम् आगतः। कारणं, शृङ्गगिरिछात्राणां शक्तिः का इति जानामि। अत्र अत्यन्तं प्रामाणिकतया शास्त्रपठनम्, अध्ययनं सर्वं जायते, अभिव्यक्तिः न जायमाना अस्ति। अतः अभिव्यक्तिपोषणार्थमेव इयं कार्यशाला। मया पूर्वमपि निवेदितं खलु, बह्व्यः कार्यशालाः अत्र स्युः, परन्तु अभिव्यक्तिकेन्द्रिता कार्यशाला इयमस्ति। अतः इतः परम् अभिव्यक्तिः जायतां, लेखने कथने च अभिव्यक्तिः जायताम्। अत्र अग्रे का नाम शैली, सहजं पश्यन्तु, भवतः नाम किमिति प्रष्टुं शक्यते, परन्तु प्रकाराः कति सन्ति पश्यन्तु। आर्य, किन्ते नाम, किन्नाम भवतः, कैरक्षरैः भूषितो भवान्, किम् अभिधानोऽसि, किं तद् अभिधानं भवन्तं विभूषयति, केन नाम्ना ध्यातव्यो भवान्, केन नाम्ना जनैरभिज्ञायसे त्वं, केन अभिधानेन प्रसिद्ध्यसि, नाम किं, केन पदेन भवन्तं पितरो व्यभूषयतां, केन पदेन पितृभ्याम् आदौ आहूतः, कानि तान्यक्षराणि भवन्नाम शोभयन्ति। भवतः नाम किमिति प्रष्टुम् एतावन्तः वाक्यविशेषाः प्राप्तुं शक्यन्ते। केवलं भवतः नाम किमिति प्रष्टुम् एतस्यैव शैली इति उच्यते। शैल्यन्तरेण पृच्छाकरणम् इति वदामः किल, एवम् अस्माभिरपि नानारीत्या प्रयोगाः करणीयाः। कारणम्, अहं ग्रामं गच्छामि इति वाक्यमस्ति, सर्वकथासु सर्वसमयेषु इदमेव वाक्यं प्रयुज्यते चेत् सुन्दरं वा? तदा अस्माभिः नूतनशैल्यः अवगन्तव्याः। अहं ग्रामगमी, अहं ग्रामगामी, अहं गतग्रामः, ग्रामगतः अहम्, अथवा ग्रामं व्रजामि, ग्रामव्रजनोत्सुकः, बहुविधाः प्रयोगाः करणीयाः। तथा किञ्च सन्दर्भानुसारेण शैल्यन्तरं, पदान्तरं, प्रयोगान्तरं, वाक्यान्तरम् अपेक्षितं भवति। तदर्थं भाषायाः बहुधा अध्ययनानि अपेक्षितानि। तानि अध्ययनानि अस्माकं वाचं पुष्णन्ति, तेनैव अस्माकं भाषा समृद्धा भवति। एकं निवेदनम् अत्र भवत्सु एकः प्रश्नः, कति जनाः शास्त्राणि रचयितुं शक्नुवन्ति? शास्त्राणि कति, कथाः कति? कदाचित् शतशः मानेन शास्त्राणि स्युः न वा? कथाः लक्षशः मानेन सन्ति। कथां स्रष्टुं सर्वेपि शक्नुवन्ति, सर्वेषां जीवनमपि काचित् कथा एव खलु। अवश्यं भवद्भिः कथाः रच्यन्ताम्। इदानीं भवतां
कृते एकः प्रश्नः, भवताम् आनन्दकालः यः भवति, सन्तोषकालः, आनन्देन कञ्चन कालम् अर्धघण्टां सायम् उपविशन्ति इति मन्यतां, तदा किं कुर्वन्ति? किमपि चिन्तनं क्रियते, भजनं क्रियते, ध्यानं क्रियते, एवमस्ति खलु? मम तु प्रायः पद्यरचना अधिकतया भवति। आचार्यैः यदा आहूतं मया चिन्तितम्, अहम् अत्र कथम् अर्हः, अहम् अधिकारी वा? यतः मया कथारचनापेक्षया कथारचना बहुधा न क्रियते, कथमहम् अधिकारी इति मया चिन्तितं। परन्तु पद्यरचना प्रायः बहुधा क्रियते, प्रत्यहं किञ्चिद्वा पद्यरचना क्रियते, तद् मनसि निधाय अत्र अहम् अङ्गीकृत्य आगतवान् अस्मि। ततः प्रत्यहं किमपि रच्यतां, तेन भवतां कश्चन आनन्दः जायते। अग्रे इदं कदा आरभ्य इति प्रष्टुम् एवं प्रयोगः। कुतस्तावदेवं, कस्मादिदं, कदा आरब्धमेवम् अथवा कदा आरब्धमिदम्, आकस्मात् एवं प्रवर्तते, तत्र अवधौ प्रयोगः। प्रवर्तमानस्य अस्य क्रियाविशेषस्य प्रणवः कदा जातः? प्रणवः आरम्भः ओंकारः। अस्य क्रियाविशेषस्य प्रणवः कदा जातः? अस्य ओंकारः कदा अभूत्? अस्य श्रीकारस्य मुहूर्तं कदा जातम्? एवमेव कियदादिकम् इदं प्रवर्तते, समासशैल्या कियदादिकम् इदं प्रवर्तते। एवं बहुधा शैल्या एकमेव वाक्यं वयं प्रयोक्तुं शक्नुमः, तथा प्रयोगाः अपि करणीयाः। सर्वकथासु सर्वसन्दर्भेषु एकविधः एव शैली न युज्यते। रावणपात्रस्य निरूपणं यदा क्रियते तदा भाषाशैली अन्या अपेक्षिता। शबरीपात्रस्य निरूपणे रावणपात्रस्य शैली न शक्यते। ओजोगुणेन रावणस्य भाषणानि वयं प्रयोक्तुं शक्नुमः, परन्तु शबर्याः भाषाशैली ओजोगुणेन न, विनयान्विता भवति, न वा? अतः अस्माभिः पात्रानुसारं भाषाशैली चिन्तनीया। भाषाशुद्धताविषये प्रातः अवधानं कृतम्, एवमेव कथावाचनं कथम् इत्यादि विषये अवधानं कृतं। भाषासौन्दर्यं मम महत्त्वपूर्णः अंशः अथवा बहुधा मया चिन्त्यमानः अंशः एषः एव भवति। भाषासौन्दर्यम् इत्येव अंशः भवति, तदर्थम् अवधीयताम्। किञ्चिदिव परिशील्यते चेत् भाषाशैलीशास्त्रम् इत्यत्र शैली, रीतिः, प्रकृतिः दृश्यतां, सर्वमपि अवगम्यते। शैली, रीतिः, प्रकृतिः, स्वभावः, प्रकारः, विधः, वैविध्यं, बहवः शब्दाः सन्ति। इदं सर्वमपि प्रयुज्यते। एवमेव देशतः प्राच्या, उदीच्या, दाक्षिणात्या, औत्तराः शैली एवं प्रयोगः क्रियते। प्रकारान्तरतः वैदर्भी, गौडीया, पाञ्चाली, लाटीया तत्र प्रयुज्यते। कालतः प्राचीना शैली, अर्वाचीना शैली, पञ्चमशताब्द्याः शैली, शताब्दस्य शैली एवं प्रयोगः क्रियते। एवमेव भाषातः कन्नडशैली, संस्कृतशैली, मराठीशैली प्रयोगः अस्ति वा न वा? कर्तरिशैली, कर्मणिशैली एवं प्रयोगः क्रियते। व्यक्तिभेदेन वाल्मीकिशैली, कालिदासीया शैली एवं प्रयोगः अस्ति। भोः इयं तु कालिदासीया शैली, भोः इदं तु भोजस्यैव कथनम् एवं वदन्ति वा न वा? वर्तते। एवमेव वाङ्मयप्रकारतः पद्यशैली, गद्यशैली, चम्पूशैली, नाटकशैली, व्यवहारशैली, सः तु सर्वदा शास्त्रशैल्या भाषते, प्रयोगः अस्ति वा न वा? अवश्यमस्ति। एवम् अभिव्यक्तितः उच्चारणशैली, प्रयोगशैली, कथनशैली, लेखनशैली, निरूपणशैली, एवं प्राचीनशैली, हरिकथाशैली, यक्षगानशैली, ताळमर्दल शैली, एवं बहुधा शैल्यः अपि सन्ति। अतः भवद्भिरपि अवधीयते चेत् बहु उत्तमं। वस्तुतः मम विचारः अद्य तथैव आसीत्। कथासु वाचोयुक्तिः पुनः भाषाशैली, तदर्थम् इदं दृश्यते। किञ्च भाषाशैली इत्यत्रापि पदशैली, वाक्यशैली, परिच्छेदशैली, सम्भाषणशैली, व्यवहारशैली, निरूपणशैली एवं बहुधा शैल्यः सन्ति। शैली इत्युक्ते स्टैल्स्, स्टैलिस्टिक् इत्येवम्। अग्रे च का नाम शैली, का सा शैली इति परिशील्यते चेत् अभिरुच्यनुसारं देशतः कालतो वा सत्यं सौन्दर्यं प्रकारान्तरेण निरूप्यते, सैवा शैली भवितुमर्हति। एवं का च भाषाशैली, किं पुनः भाषाशैलीशास्त्रम् इत्यस्य निरूपणं। स्टैलिस्टिक्स् ए ब्रांच ऑफ अप्लाइड लिंग्विस्टिक्स इज द स्टडी एंड इंटरप्रिटेशन ऑफ टेक्स्ट्स ऑफ ऑल टाइप्स एंड और स्पोकन लैंग्वेज इन रिगार्डिंग टू देयर लिंग्विस्टिक एंड टोनल स्टाइल। उच्चारणादि भेदेनापि शैली भेदः भवति। वेयर स्टाइल इज द पर्टिकुलर वेराइटी ऑफ लैंग्वेज, दंडकशैली, गद्यशैली, परिच्छेदशैली, परिष्कारशैली बहुधा प्रयोगः क्रियते। तदेव अत्र उक्तं। वेगः जातः चेत् कृपया वदन्तु। वेगः जातः वा? नास्ति खलु? एवमेव डिफरेंट इंडिविजुअल्स आर इदं
व्यक्तितः अथवा समूहतः भिद्यते इति। अग्रे च इदं दृश्यतां कथा खलु भवद्भिः इष्यते। पञ्चतन्त्रस्य आरम्भः कथं भवति सामान्यतः? आसीत् गोदावरी तीरे। पञ्चतन्त्रकथानाम् आरम्भः एवमेव भवति। आसीत् गोदावरी तीरे। पञ्चतन्त्र अनुपदं संस्कृतवाङ्मयवित् यः कोऽपि स्यात् अनुपदं सः कथयति, इयं पञ्चतन्त्रशैली। अनुक्षणं कथयति तथा। इत्युक्ते कायिन् इति वदन्ति खलु, चिरमुद्रा, तथा कासाञ्चित् शैलीनाम् अभिज्ञानं तेन एव ज्ञायते इति। अग्रे च अपि स्वर्णमयी लङ्का इति श्लोकः पूर्णम् उच्चार्यताम्। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गात्। अयं श्लोकः कुत्र अस्ति? कुत्र अस्ति? कुत्र अस्ति? अयं श्लोकः रामायणे नास्ति, परन्तु सर्वे किं वदन्ति? रामायणे अस्ति। किमर्थं वदन्ति? श्लोकशैली रामायणशैली एव अस्ति। तत्र आशीर्वादकाले वदामि, अन्यत्रापि आशीर्वादकाले पञ्चविंशे सर्गे कौसल्यायाः कथनं, वनगमनकाले कौसल्या पञ्चविंशे सर्गे अयोध्याकाण्डे पूर्णतः आशीर्भिः रामं प्रेषयति। तत्र ईदृशशैल्या श्लोकाः सन्ति। अपि घटिताः अप्यादयः श्लोकाः बहवः सन्ति। अतः रामायणशैली इयं शैलीका श्लोकविषय किं कारिका इत्येवं जनाः चिन्तयन्ति। इदानीम् अग्रिमवाक्यं न च वाच्यम् इत्यस्ति। का शैली इयं? शास्त्रशैली। तत्रापि नानाशास्त्रग्रन्थेषु पूर्वपक्ष उत्तरपक्षाभ्यां यत्र शास्त्रसिद्धान्तः निरूप्यते तत्र आदौ पूर्वपक्षमुपस्थाप्य न च वाच्यं, वाच्यमिति अन्ते भवति, न च इति आदौ भवति, न वा? तदेव आमां तत्त्वनिष्कर्षः। पूर्वपक्ष उत्तरपक्षाभ्यां तत्त्वनिष्कर्षः, तत् सिद्धान्तमथनं तत्र क्रियते। तत्र पूर्वपक्षनिराकरणकाले न च वाच्यं, किञ्च स्वातन्त्र्येण प्रयुक्तः नकारः अन्ते क्रियायाम् अन्वेति इति अत्र विशेषः। अनन्तरं न च बालानां सुखबोधाय इत्युक्त्वा क्रियाफलस्य परगामित्वसूचना, तत् एकं वाक्यम् उदाहृतं तत्र। अनन्तरं न केवलम् इति कश्चित् विशेषः अस्ति। न केवलम् इति एकं फ्रेस् इव अस्ति, तदाश्रित्य वाक्यं रचयितुं शक्यते वा? न केवलं सः अध्ययनं सम्यक् अध्ययनं करोति। अग्रिमवाक्यम् उच्यतां न केवलम् अध्ययनं करोति, सः सङ्गणकमपि सम्यक् जानाति, व्याख्यानमपि करोति, क्रीडादिषु अपि प्रवर्तते। न केवलम् ईदृशमस्ति खलु, न केवलं फ्रेसस्, किन्तु, यदि, तर्हि, यद्यपि, तथापि, एतादृशवाक्यानि भवतां कथां स्वरसयन्ति। एतादृशपदानि, तद्विषये भवताम् अवधानमस्ति चेत् बहुधा उत्तमम्। अग्रे अपि च इति प्रयोगः। अपि च इत्यस्य आधारेण वाक्यं किमपि? अपि च इत्यस्य अर्थः कः? कदा अपि च इति प्रयोगः भवति? सन्दर्भः कः? सन्दर्भः कः? पूर्वं किमपि उक्तं तेन सह किमपि योज्यते, न वा? इत्युक्ते अङ्गीकरणमपि अस्ति, पुनः योजनमपि अस्ति। पूर्वभागः निमेषद्वये पूर्वभागः केनापि उक्तः, उत्तरभागः अपरेण योज्यते अथवा तेनैव स्वयं योज्यते। इदानीं रामायणम् अत्यन्तं सुन्दरम्, अपि च स्वारस्यपूर्णम् इति किमपि उच्यते चेत् तदा एवं प्रयोगः। एवं बहुधा प्रयोगाः सन्ति, किञ्च एवञ्च एवं प्रयोगाः सन्ति बहुधा। एवं इदमेकम् अहम् उक्त्वा समापयामि। सः रामो वा इति प्रश्नः क्रियते। नैव न भोः इति वदन्ति। सः लक्ष्मणो वा? इतोपि निषेधप्राकर्ष्यं कल्पयित्वा नैव भोः इत्युच्यते। नायं लक्ष्मणः इत्युच्यते। नैव भोः, नायं लक्ष्मणः। अग्रे पृच्छ्यते भोः, पुनः सः पृच्छति चेत् एवम् उत्तरं भवति। भाषाशैली प्रभावः कीदृशः इति चिन्तयन्तु। भोः, नायं रामः न वा लक्ष्मणः, नापि भरतः न वै शत्रुघ्नः, न कथञ्चन सुग्रीवः, अयं हि देवदत्तः भोः। अत्र भाषायाः प्रभावः कीदृशः? ईदृशवाक्यानि नित्यव्यवहारे, कथायां, साहित्यसृष्टौ अपेक्ष्यन्ते। एवम् अत्र
एतेषां सर्वेषामपि निर्वहणं सर्वमपि शास्त्रीयचिन्तनमपि शक्यते, परन्तु समयोपि गतः अस्ति। एवं बहवः अंशाः दण्डकशैली इदमेकम् उक्त्वा वयं समापयामः। केवलं स्वयं स्वरचना एव अस्ति। महितभरतदेवि वङ्गे कलिङ्गे च काश्मीर काम्भोज कर्णाटगान्धार काशी महाकोसलादिष्वनन्तेषु देशेषु गेहे मठे राजगोष्ठ्यां समुद्रे हिमाद्रौ महेन्द्रे गुहायां कुटीरे समन्तान्नुते सन्नुते सन्नुतर्षिप्रकर्षार्चिते कालिदासादिभिर्भोज भासादिभिः पूर्णतो लङ्कृते सरसि लीयसे मोदसे शोभसे एकमेव पदं पूर्णतः पूजितोद्धारकाखण्ड सम्पत्सु सत्वार्य विद्वत्क विप्रेरकाचार्य वक्त्रोत्थ सद्वाक्कथाकोश चम्पू महाकाव्य कादम्बरी गद्य भाणादि सद्रूपकस्तोत्र कुल्यान दह्रादिनी संगतापार साहित्य गंगान्तरंगाय माणाग्रवागर्थ दाम्पत्य सौन्दर्य तत्त्वायसे वाणी वैभवमिति दण्डकं तद्दण्डकस्य दण्डकशैल्याः परिचयाय इदम् अत्र दर्शितम्। एतावत्पर्यन्तम् अत्र अवकाशः कल्पितः। अत्यन्तं धन्यतया इदं व्याख्यानम् अत्र समर्पयामि मातुः पदतले चरणकमलयोः। नमो नमः। प्रायः सार्धैकघण्टाकालं यावत् व्याख्यानं कृतवन्तः डाक्टर् उमामहेश्वर महोदयः। तेषां कृते अहं सान्दर्भिकं कार्तज्ञं समर्पयामि। अधुना इतः परं भोजनार्थं भवन्तः सर्वे गच्छन्तु। बालिकाः बालिकाछात्रावासं प्रति गच्छन्तु। बालकाः बालकछात्रावासं